अथ श्रीकुलदेवी स्तोत्रम्। ध्यानम्। कुलदेवी महाभागे कुलाद्रिकृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। ॐ कुलदेव्यै नमः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी। कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी। कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीकुलदेवी स्तोत्रम्। अथ श्रीरुचिमुनिकृतं पितृस्तोत्रम्। रुचिरुवाच। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यतेजसाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदान्। मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तां नमस्यामहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्नभसस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रेन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसो स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। रुचिरुवाच। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यतेजसाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा। सप्तर्षीणां तथान्येषां तां नमस्यामि कामदान्। मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तां नमस्यामहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्नभसस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रेन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसो स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यतेजसाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदान्। मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तां नमस्यामहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्नभसस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रेन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसो स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यतेजसाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदान्। मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तां नमस्यामहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्नभसस्तथा। ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रेन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसो स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितृनहम्। अग्निशोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यतेजसाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदान्। मनवादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तां नमस्यामहं सर्वान् पितृनप्सो दधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्नभसस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रेन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसो स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितृनहम्। अग्निशोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीरुचिमुनिकृतं पितृस्तोत्रम्। अथ श्रीपञ्चदेवतास्तोत्रम्। गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तेन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपान् एकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहं। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषो। अधः पतत्येषु भिदां दधानो भाषन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देव पञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तेन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषो। अधः पतत्येषु भिदां दधानो भाषन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देव पञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तेन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषो। अधः पतत्येषु भिदां दधानो भाषन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देव पञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तेन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब। विष्णुसूर्यान्नमाम्यहं। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहं। सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषो अधः पतत्येषु भिदां दधानो भाषन्त एवं मुनयोच्युताश्रयाः। गणेश विष्णु सूर्येश दुर्गाख्यं देव पञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तेन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भुशिवा सूर्य गणेशाख्यान्नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान्नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम्। सूर्यविष्णुशिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषो अधः पतत्येषु भिदां दधानो भाषन्त एवं मुनयोच्युताश्रयाः। श्रीपञ्चदेवतास्तोत्रम्। अथ श्रीकालभैरवस्तोत्रम्। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्या मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते। पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्या पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशी निवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्या मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्या पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशी निवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्या। मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्या मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम। हर्षप्रवरदायिने नमो जम्भारिमोक्षाय नामैश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्य मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमोक्षाय नामैश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्य मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय। कालाय क्षेत्रवासिने नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामैश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्य मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशी निवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामैश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्य मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशी निवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। देवा ऊचुः नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं बटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालने विद्यानां गुरवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वशङ्कराय राजन्य मौलन्यस्तनिजान्ध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयाय ते वेतालभूतकोष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालिने नमो ब्रह्मादिभर्वन्द्य पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निहफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। श्रीकालभैरवस्तोत्रम्।